ॐ गुरुभ्यो नमः हरिहो गणा गणपतिकुं हवामहे कविं कवीनां उपमस्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनस्वन्वह्नोतिभिः ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यभूतोतैशवे नमः नमस्ते अस्तु धन्वने बाहुव्यामुदते नमः हातैषुः शिवतमाशिवं बभूव ते दनुः शिवा शरव्यायायतवत्तवतया नो रुद्रमुडया आते, आते पापकाशिनी या नस्तनु वा शन्तमया गिरिशन्ताभिचकशीः यामीशुं गिरिशन्त हस्ते बिभर्त्यस्तवे शिवं गिरित्रतां कुरुवाहिगुंशीःपुरुषं जगतु शिवेन वचसा त्वा गिरिशाच्च नः सर्वमिज्जगदयक्षगुं सुमना हसतु अद्य वक्ता प्रदमो दैव्यो विशगुश्च सर्वान् जम्बयन् सर्वाश्च यातु दान्यो यास्ताम्रोऽरुणभूतब्रुसुमङ्गलः ये चे मागुं रुद्रा अभितो श्रिताः सहस्रय सो वैशागुं हेडैमहे सम्पति नीलग्रीवो विलोहितः तैनं गोपादृ सन्मधुसन्मधुहार्यः इनं विश्वाभूतानि सदृष्टो मुनयाति नः नमोऽस्तु नीलग्रीवाय सहसाक्षाय मेनुषे अतो ये अस्य सत्त्वानोऽहं तेभ्यो करन्महा प्रमुञ्चदन्वनस्व उभयोरार्तियोज्यश्च ते हस्तैशव परता भगवो पपदनुस्त्वसगुं सहस्राक्षतेषु दे वीर्यशल्यानां मुखा शिवो न सुमना भवा विजयिधनुः कबर्दिनो विषन्दो बाणावात एषन्न शेषवाभ्रूर्येणुष्टमहस्ते बभूव ते धनुः अस्मान् विश्वतस्य मयक्षया परिन्दुजस्ते अस्त्वायुधायानातताय तृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव दन्वने हे दन्वनो हेतिरस्मान्वृणक्तु विश्वतः अदो यषुधिस्तवारे अस्मिन्निदेहित श्रीशम्भवे नमः ते अस्तु विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः नो हिरण्यबाहवे सेनान्ये दिशां पतये नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमः सस्पिञ्जराय त्रिश्रीमते पतीनां पतये नमो नमो बप्लुषाय नाम पतये नमो मो हरिकेशायोपवीतिने पुष्टानां पतये नमो मो भवस्य हेत्यै जगतां पतये नमो मो रुद्राया तथा विने खेत्राणां पतये नमो असूताय हन्त्याय वनानां पतये नमः नमो रोहितायस्तपतये वृक्षाणां पतये नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम। भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नोच्चैर्घोषायाक्रन्दयते पत्यीनां पतये नमः कृत्स्नभीताय धावते सत्त्वानां पतये नमः नमः सहमानाय निव्याधिना अव्याधिनीनां पतये नमः ककुभाय निशङ्गिणे स्तेनाम् पतये नमः निशङ्गिण इषुधिमते तस्कराणां पतये नो नम। नमो वञ्चते परिवञ्चते स्थायूनां पतये नमः नमो निचेरवेपरिचरायारण्यानां पतये नसृगाविभ्यो जुषविंसद्भ्यो मुष्पतां पतये नो नद्भ्यो नक्तञ्चरद्भ्य सरकृतानां पतयेन वुष्णेशिनेगिरिचराय कुलिञ्चानां पतये नो नम इषुमद्भ्यो दन्वान्भिभ्यश्च वो नमो नम अतन्वानेभ्यः प्रतिदत्तान्वेभ्यश्च वो नम नमायुज्यद्भ्यो विसृजद्भ्यश्च वो नमो सद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयनाशयनाभ्यश्च वो नमः स्वापद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्टभ्यो धावद्भ्यश्च वो नमो सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च भो नमः नम आव्याधिनेभ्यो विविद्यन्तेभ्यश्च वो नमः नमवगणाभ्यस्त्रगुंहतिभ्यश्च वो नमो नमो गृस्सेभ्यो गृस्पतिभ्यश्च वो नमः नमो वव्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्चो नमो नमो रतिभ्यो रथभ्यश्चो नमो नमो रतेभ्यो रथपतिभ्यश्च वो नमो सेनाभ्यः सेनानिभ्यश्च वो नमः ृभ्यश्च संग्रहितृभ्यश्च भो नमः हस्तख्यभ्यो रथकारेभ्यश्च नमः कुलालेभ्यः कर्मारेभ्यश्चिष्टेभ्यो निषादेभ्यश्चुकृभ्यो दन्वकृभ्यश्च भो नमः नमो मृगयुभ्यश्च निभ्यश्चभ्यस्वपतिभ्यश्च वो, नम। वो नम। नमो वो नम नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च सतधन्वने च नमो गिरिशाय च शिपिनिष्टाय च नमो बीडुष्टमाय चेशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्ध्वने च नमो अग्भ्यय च प्रथमाय च नम आशवे चाजिराय च चा। नमः शीघ्राय च शीभ्याय च चा। नमूर्ण्याय चावास्वन्याय च चा। नमः श्रो

य च प्रतिसर्याय च नमो याम्याय च केम्याय च नमो उर्वर्याय च कल्याय च नमः श्लोक्याय च वासन्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमःणाय च शूरदाय च नमः शूराय चावबिन्दते च चा। नमो वर्मिणे च वरुदिने च नमो बिल्मिने च कवचिने च श्रूताय च सूत्रसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो दृष्णवे च प्रमृषाय च दूताय च प्रहिताय च नमो निषङ्गिणेच्छेषु च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः शुध्याय च सारस्याय च नमो नाध्याय च वैसन्ताय च नमः कूप्याय च वाच्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नम इद्रियाय चातप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शाङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमसाराय नमः शम्भवे च वयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीयाय च कूर्याय च नमः पार्याय चावर्याय च नमः प्रतरणाय चोतरणाय च नमादार्याय चानाध्याय च शाप्याय च फन्याय च नमः शिकध्याय च प्रवाह्याय च नम इरिण्याय च प्रपथ्याय च नमः किं शिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठाय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काठ्याय च गह्वरेष्ठाय च नवो चा, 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 नमो हृद्याय च निवेश्याय च नमः पागुं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लो लोप्याय चोलभ्याय नम च नमो ऊर्व्याय च शून्याय च नमः पर्ण्याय च पर्णश्रद्ध्याय च नमोऽपगुरमाणाय च विष्णुते च नमः अक्किदते च प्रकिदते च नमो वः किरिकेभ्यो देवानागं हृदयेभ्यो नमो वीक्षिणकेभ्यो नमो विच्छिन्वत्केभ्यो नमः आनिर्वेभ्यो नमः अमीवत्क्येभ्यः नीललोहिता येषां पुरुषाणामेषां पशूनां मा भयमारो मो येषां किञ्चनाममत् या ते तनो शिवा विश्वाहजी शिवा रुद्रस्य वेषजीतया नो मृडया जीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयध्वीराय प्रवरामहे पतिम् यदा नः समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्छं चयोश्च मनुराय जे पिता तदश्यामा रुद्रप्रणीतौ मानो, मानो अर्पकं मान भुक्षन्तमुत मान भक्षितं मानोवधी पितरं मोत मातरं प्रिया मानस्तनुवो रुध्ररीरिषा मानसोकेतनये मानहायुषि मानो गोषु मानो अश्वेषु रीरिषः िरान्मानो रुद्रभामितो वदिर् विष्मन्तु नमसा विधेमते आरात्ते गोग्नो उत पूरुषग्ने क्षयध्वीराय संस्मेते अस्तु क्षाच नो अधि च देव बृह्यादा च न शर्म यच्चिबर्हा श्रुतं गर्दसदं युवानं मृगन्न भीममुपहत्मुग्नम् रुढाचरित्रे रुद्रस्तवानोऽन्यन्तेऽस्मिन्निवपन्तु सेना परिणो रुद्रस्य हेतिर्वृणत्तु परिद्वेषस्य दुर्मतिरघु अवस्थिरा मघवध्यस्तनुष्य मीढ्वस्तोकायतनयाय मृडया मीडुष्टुमशिवतमशिवो नः सुमनाभवा परमे वृक्षायुधन्निधाय कृतिं वसान आचरपिनाकं बिभ्रदागये अस्तु भगवः यास्ते मस्मन्नि वपन्तुताः सहस्राणि सहस्रदा सहस्रदाबाहूस्तव हेतयः तासामीशानो भगवः पराचीना मुखकृदीः सहस्राणि सहस्रशोये रुद्रादिभूम्याम् तेषागुं सहस्रयो जने वधन्वानि तन्मसि अस्मिन् हत्यर्णवे अन्तरिक्षुविभवा अधिनीलग्रीवाः सितिकण्ठाः सर्वा अधः क्षमाचरानीलग्रीवाः शितिकण्ठादिवगुं रुद्रामुपश्रिताः ये वृक्षेषु नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विषिकाशकपर्दिनाः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनां ये पदां रक्षय ऐलभृदा यव्युदः ये तीद्धानि प्रचरन्ति स्पृहावन्तो निषङ्गिणः या एतांवतं भूयागुंसश्च दिशो रुद्राभितस्तरे एषा गुंसहस्रयो जने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये ये अन्तरिक्षे ये दिवि एषा मन्ना वातो वर्षविषवस्थेभ्यो दशप्रार्ची दशदक्षिणा दशप्रातीची दशोदीची दशोर्दास्तेभ्यो नमस्ते नो मृडयन्तु तेयं भीष्मो यश्च नो द्वेष्टितं भोजम्भिदधामि त्र्यम्बकं यजामहे सुदन्धिं पुष्टिवर्दनं उर्वारुकमिग् वन्दनान् रुद्रो अग्नौ यो योऽसुयभोषधीषु यो रुद्रो विश्व विवेश तस्मै रुद्राय नमोऽस्तु सुुहि यः श्विशुसुधन्वा यो विश्वस्य क्षयतिभेषजस्या यक्ष्वामहेशो मनसाय रुद्रं नमो निर्देवमसुरं दुवस्य अयं मे हस्तो भगवानयं मे भगवत्तरः अयं मे विश्वभेषजोयुगुं शिवाभिमर्शनः एते मध्याहन्तवि सहस्रमयुतं पाशाहन्तस्य माययानवृज्यवे स्वाहा मृज्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युद्मे पाहि प्राणा ग्रन्थिरसि रुधोम विषादकम् तेनाने पायस नमो रुद्राय विस्तवे द्वितीयमे पाहि सदा शिवो ओम शान्तिः शान्तिः